एतावत् पर्यन्तं प्रथमपादः उक्तः। इतः परं द्वितीयपादे तृतीयपादे च द्वितीयपादे तृतीयपादे च कर्मभेदक प्रमाणानि साक्षात् निरूप्यन्ते। भावना भेद फलीभूत अपूर्व भेद उपयोगी भावार्थाधिकरण रूप उपोद्घात प्रसक्त अनुप्रसक्तादौ समाप्ते अधुना शब्दान्तरात् भेदः अभिधीयते इति। तत् ಕೂಡ अत्र एवं भवति। भावना भेदे सति अपूर्व भेदः भवति। प्रथम पादे प्रथम अधिकरणे एवं उक्तम्। भावना भेदः एव अध्यायार्थः उचित तदर्थत्वेन अपूर्व भेदः उच्यते, उचित धात्वर्थ भेदः उच्यते इत्युक्तम्। तत्र अपूर्व भेदः भावना भेदेन भवति। अपूर्व भेदस्य उपयोगी किं भवति? भावार्थाधिकरणं भवति। अपूर्व भेद उपयोगी भावार्थाधिकरणम् एवं किल। तत्र अपूर्वं कस्मात् पदात् अपूर्वकरणं कस्मात् पदात् लभ्यते इति प्रतिपदाधिकरणे भावार्थाधिकरणे च विचारितम्। अनन्तरम् अपूर्वम् अस्ति वा न वा इति विचारितम्। अनन्तरम् इदम् अपूर्वम् आत्मनिष्ठं वा अन्यत्रापि वर्तते वा इति विचारितम्। एवं प्रसक्तानुप्रसक्त्या कियत्सु पदेषु मन्त्रत्वं समाप्यते इत्युक्तम्। मन्त्रलक्षणम् उक्तम्। यजुष्टं कियत्सु पदेषु समाप्यते इति विचारितम्। अनन्तरम् अनुषङ्गः प्रसङ्गात् विचारितः। अनुषङ्गस्य अपवादः कुत्रचित् उक्तः। एवं स्थिते शब्दान्तरात् कर्मभेदः उच्यते। ज्योतिष्टोम प्रकरणे प्रसिद्धानि त्रीणि वाक्यानि। सोमेन यजेत, हिरण्यम् आत्रेयाय ददाति, दाक्षिणानि जुहोति इति त्रीणि वाक्यानि सन्ति। यजेत, ददाति, जुहोति इति त्रयः धातवः भिन्नार्थकाः। तक्रं कौण्डिन्याय ददाति इत्यस्ति, दाक्षिणानि जुहोति इत्यस्ति। तत्र दाक्षिणा इति होमनाम। तत्र विभिन्न धात्वर्थानां भावनाभेदबोधकत्वम् अस्ति वा न वा इति विचारः। एते धात्वर्थाः भिन्नाः। दानं, होमः, यागश्च भिन्नाः। एवं विभिन्न धात्वर्थकानाम् आख्यातानां भावनाभेदबोधकत्वम् अस्ति वा न वा इति विचारः। तत्र पूर्वपक्षी मन्यते ज्योतिष्टोमेन तत्र पूर्वपक्षी मन्यते स्वर्गं फलम्। आर्थी भावना नाम स्वर्ग फलिका भावना। तस्यां भावनायां विहितायां तदनुवादेन सोमेन यजयते इति वाक्यं सोमविशिष्ट यागं विदधाति। एवञ्च भावनाभेदः नास्ति। ज्योतिष्टोमेन यजेत इति वाक्यमस्ति।
ज्योतिष्ठोमेन यजेत इति वाक्ये ज्योतिष्ठोमेन यजेत स्वर्गकामः इति वाक्ये स्वर्गफलिका भावना विधीयते। अनन्तरं सोमेन यजेत इति वाक्यमस्ति। तत्र सोमविशिष्टयागः विधीयते। हिरण्यमात्रेयाय ददाति इत्यस्ति। तत्र आत्रेय संप्रदानक हिरण्यविशिष्टदानं विधीयते। आत्रेय संप्रदानक हिरण्यविशिष्टदानं विधीयते। अनन्तरं दाक्षिणानि जुहोति इत्यत्र दाक्षिणहोमः विधीयते। एवम् अस्ति क्रमः। एतानि त्रीण्यपि वाक्यानि याग दान होमान् विदधति। त्रीण्यपि वाक्यानि याग दान होमान् विदधति। तत्र प्रश्नः भवति, एकं ज्योतिष्ठोम यागं प्रति त्रीणि कथं विधीयन्ते? तत्र उत्पत्तिशिष्टगुणबलीयस्तुमिति न्यायः वर्तते किल। उत्पत्तिवाक्ये यः गुणः उक्तः सः गुणः बलवान् इति प्रश्नः। अत्र उच्यते अयं न्यायः अत्र न प्रवर्तते। कुतः? ज्योतिष्ठोमेन यजेत स्वर्गकामः इति वाक्ये एव भावना विधीयते। एतानि अन्यानि त्रीण्यपि वाक्यानि उत्पन्नशिष्टान्येव। उत्पन्नशिष्टत्व अविशेषे अयं बलवान् अयं न बलवान् इति कथम्? सर्वेषां तुल्यत्वमेव। यदि भावनाबोधकवाक्ये एव कश्चित् गुणः विधीयेत तर्हि तस्य बलवत्वात् अन्येषां प्रवेशः न भवति। ఇది పంచమి చేసావా ఫోటోలో? किं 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 क्रियते? म्यूट् कुर्वन्तु। तत्र तदनुवादेन सोमादिवाक्यैः सोमादिविशिष्टयागादिविधानात् सर्वेषां च उत्पन्नशिष्टत्वेन गुणान्वय उत्पन्नशिष्टत्वेन गुणन्यायाभावात् न भावनाभेदः। गुणन्यायाभावात्। गुणन्यायो नाम सा वैश्वदेव्यामीक्षा वाजिभ्यो वाजिनम् इति वाक्ये गुणन्यायः उक्तः। तप्ते पयसि दधि आनयति सा वैश्वदेवी आमीक्षा। आमीक्षा तावत् कठिनो भागः। सः कठिनो भागः वैश्वदेवो भवति। विश्वे देवताको भवति। अवगतं वा? विश्वेदेव देवताकः सः कठिनभागः भवति। वाजिभ्यो वाजिनम्। वाजिनमिति यः जलभागः वर्तते सः द्रवभागः वाजिनम् इत्युच्यते। तत् वाजिनं गुणान्तरं भवति इति कृत्वा वाजिनयागः भिन्नः इति उच्यते। वैश्वदेव्यामीक्षा इति विधिवाक्ये आमीक्षा गुणः उक्तः। आमीक्षा गुणेन अवरुद्धम् इति कृत्वा आमीक्षा गुणेन अवरुद्धम् इति कृत्वा वाजिनगुणः वैश्वदेवयागे न निविशते। ज्ञातं वा? इति अतः तत्र भवतु भावनाभेदः। अत्र किमर्थं भावनाभेदः वक्तव्यः इति पृच्छन्ति। अत्र कश्चित् विषयः मया त्यक्तः इदानीम् उच्यते। प्रभावल्याम् उक्तः विषयः। अत्र उपोद्घात प्रसक्त अनुप्रसक्त इति पङ्क्तिरस्ति किल मूले। तद् व्याख्यानं कृतम्। भावार्थाधिकरणरूपः उपोद्घातः स्तुतशस्त्राधिकरणान्तः। स्तुतशस्त्राणां तावत् अपूर्वार्थत्वम् इत्युक्तं किल।
तावत्पर्यन्तम् एकः उपोद्घातः तत्प्रसक्तं मंत्रगत आख्यातस्य विधायकत्वम् अस्ति वा न वा इति विचारणं यस्योभयगं हविरार्तिम् आर्चेत् इत्यत्र आर्चेत् इति आख्यातस्य विधायकत्वम् अस्ति वा न वा इति विचारः तदनुप्रसक्तं तत्र मंत्रत्रैविध्यम् ऋग्मन्त्रः साममन्त्रः यजुर्वेदमन्त्रः इति मंत्रत्रैविध्यम् अनन्तरं चातुर्विध्यं निगदानाम् अपि यजुरन्तर्गतत्वे सति मन्त्रत्वमस्ति तदपि उक्तमस्ति तद् अनुप्रसक्तं किं भवति कियति पदसमूहे कियत्सु पदेषु यजुष्टं समाप्यते इति विचारणं वर्तते किल अर्थैकत्वात् एकं वाक्यं साकाङ्क्षं चेत् विभागे स्यादिति अनन्तरं तत्र अनुषङ्गादिकं तत्त्वसक्तमस्ति इत्यस्य विवरणं सम्यक् कृतमस्ति प्रभावल्या अतः मया पुनरेकवारं तत् पाठितं वर्तते तत्र पूर्वम् उक्तस्य त्यागे पुनः कथनं शास्त्रे सिंहावलोकनम् इत्युच्यते पूर्वम् उक्ते सति अनुक्तभागः यदि भवति तस्य कथने शास्त्रे सिंहावलोकन न्यायः इत्युच्यते तत्रापि किञ्चित् एक्स्क्यूस् अस्ति एक्स्क्यूस् इति वदन्ति किल तत्र पूर्वं वक्तव्यमासीत् त्यक्तम् इदानीं कथं भवता उच्यते इत्युक्तं सिंहावलोकनन्यायेन उच्यते सिंहावलोकनन्यायेन तत्र सिंहः तावत् गच्छन् भवति द्रष्टव्यम् अदृष्ट्वा उपरि गच्छति तत्र गत्वा मुखं परिवर्त्य एवं पश्यति सिंहावलोकनन्यायः इति शास्त्रकाराः वदन्ति अस्तु इदानीं पूर्वपक्षी पृष्टवान् किम् तत्र सोमेन यजेत हिरण्यमात्रेयाय ददाति दाक्षिणानि जुहोति इत्यत्र कर्मभेदः नास्ति एतानि त्रीण्यपि वाक्यानि ज्योतिष्टोमयागाङ्ग भूतानि कर्माणि विदधति इति भावनाभेदः नास्ति इति न च अनेकधात्वर्थानां एकजाति यत्र जन्यत्वा सम्भवः बाधकाभावात् वदति एकजातीययत्नेन दानं होमः यागः इति विजातीयाः धात्वर्थाः कथं भवेयुः अनेकधात्वर्थानाम् एकजातीयप्रयत्नेन कथं सम्भवः इति पृच्छति तत्र बाधकाभावात् भवतु का हानिः यथा वा समूहालम्बनज्ञाने अनेक विषयकत्वं स्वीक्रियते तथा यत्नस्यापि विभिन्न अनेक धात्वर्थ विषयकत्वं स्वीक्रियते अनेक धात्वर्थ विषयकत्वं स्वीक्रियते समूहालम्बनज्ञानं वर्तते घटपटौ इति तत्र एकमेव समूहालम्बनज्ञानं घटं पटं च यथा विषयीकरोत् तद्वत् अत्राय भवितुमर्हति न च प्रकृत्यर्थान्वित स्वार्थ अभिधायकत्वात् प्रत्ययानां फलवाक्यस्थेन आख्यातेन धात्वर्थ अनवच्छिन्न शुद्ध भावना विधान अनुपत्तिः अत्र पृच्छति पश्यतु ज्योतिष्टोमेन यजेत स्वर्गकामः इति वाक्यं तत्र ज्योतिष्टोम भावना विधीयते ज्योतिष्टोम भावना फलभावना विधीयते परंतु सा भावना किं रूपा यागभावना वा दानभावना वा होमभावना वा इति पृष्टे सा तु भावना नाम प्रयत्नः सोमेन यजेत हिरण्यमात्रयाय ददाति इति वाक्येभ्यः सोमविशिष्ट यागदानादिकं विधीयते ज्ञातं वा न वा परन्तु ज्योतिष्टमवाक्येन किं विधीयते
केवल भावना विधीयते स्वर्ग भावना विधीयते तत्र पृच्छति ज्योतिष्ठोमेन यजेत स्वर्गकामः इत्यत्र धात्वर्थ अविशिष्टा शुद्ध भावना कथं विधातुं शक्यते इति प्रश्नः ज्ञायते वा तत्र भावना नाम प्रयत्नः प्रयत्नस्तावत् शुद्धः कथं विधातुं शक्यते काचित् स्त्री वर्तते तां वदामः इयं माता इति सर्वे वदन्ति इति मन्यते माता इति कथनमात्रेण सा माता भवति वा माता इत्युक्तौ कस्यचित् माता इति वक्तव्यम् अततो गत्वा अस्माकं ग्रामे सर्वेषाम् इयं माता इति वक्तव्यम् पूज्यार्थे मातृशब्दप्रयोगः इति वा वक्तव्यम् परन्तु असम्बन्धिकतया इयं माता इति कथयितुं शक्यते वा इयं माता इति कथयितुं न शक्यते तद्वत् क्रियाविशेषं विहाय प्रयत्नरूप भावना बोधकत्वं कस्यचित् वाक्यस्य सम्भवति वा प्रयत्नः इत्युक्तौ कस्मिन् विषये प्रयत्नः इति प्रश्नः भवत्येव इति प्रश्नः तत्समाधानं वदति सत्यं ज्योतिष्ठोमेन यजेत स्वर्गकामः इत्यत्र यजेत इति अस्ति आख्यातेन यागविशिष्टा भावना अविधीयते परन्तु तत्र विधिव्यापारः नास्ति यजेत इत्यत्र यागविशिष्टभावनैव अभिधीयते परन्तु यागांशे विधेर्व्यापारः नास्ति नाम विधिः शाब्दी भावना यागविशिष्टं भावनां नाभिधत्ते वाक्यम् अन्यथा प्रयुक्त विधिः शाब्दी भावना यागविशिष्टाम् आर्थी भावनां न विषयीकरोति यद्यपि अत्र यागो बोध्यते यजेत इत्यत्र यजिना तथापि यागविशिष्ट भावनायाः तत्र विषयीकरणे शाब्दी भावनायाः तात्पर्यं नास्ति विधिव्यापारः तत्र नास्ति इति उच्यते अत एव गुणफलसम्बन्धस्थलम् तत्र यजेत स्वर्गकामः इत्यस्ति तत्र यागविषये शाब्दी भावनायाः तत्र व्यापारो नास्ति केवलं स्वर्गविशिष्टभावनामेव विधिः बोधयति इति भवता उच्यते किं प्रमाणं तादृशं स्थलमस्ति वा शास्त्रे अतएव पूर्वपक्षे मीमांसाशास्त्रे पूर्वपक्षे अयमेव विशेषः पूर्वपक्षे बहून् न्यायान् तत्र आनयति काव्यकाराः वदन्ति अथवा प्रतिपक्षस्य वर्णयित्वा बहून् गुणान् इति कश्चित् श्लोकः वर्तते प्रतापरुद्रीये किं भवति प्रतिपक्षस्य सम्यक् गुणवर्णनं कर्तव्यं तादृशं रावणं रामः जघान इत्युक्तौ रामस्य वैशिष्ट्यम् इत्यपि काव्यरीतिः भवति इति तद्वत् अत्र पूर्वपक्षेषु बहून् न्यायान् सञ्चारयति एतावन्तः न्यायसञ्चाराः पूर्वपक्षे क्रियन्ते चेत् सिद्धान्ते तावन्तः न्यायसञ्चाराः प्रकृते अलग्नकाः इति वक्तव्यं बहु क्लेशः बहुभिः न्यायैः पूर्वपक्षे समर्थिते सति एते न्यायाः पूर्वपक्षसमर्थकाः न भवन्ति इति सिद्धान्तिना वक्तव्यम् अस्तु तत्र गुणफलसम्बन्धविधिः दध्नेन्द्रियकामस्य जुहुया गुणफलसम्बन्धविधिः फलम् इन्द्रियं दध्ना ओमाश्रितेन दध्ना भावयेत् इत्युच्यते तत्र धात्वर्थ अनुवादः किल किं विधीयते दधि विधीयते किमर्थं विधीयते इन्द्रियार्थं विधीयते दध्ना इन्द्रियकामस्य जुहुयात् एवं किल परन्तु जुहुयात् इत्यस्य अनुवादः
तस्य गुणस्य दध्ना कश्चित् व्यापार विशेष अपेक्षितः केवलस्य व्यापार अनाविष्टस्य प्रकरणत्वं तु नास्ति कोऽस व्यापारः इति चेत् प्रकरणे पठितः होम एव व्यापारः होमाश्रितेन अग्निहोत्र होमाश्रितेन दत्त्वा फलं भावेदित्युच्यते अत एव च फलवाक्ये यजि प्रकृत सर्वधात्वर्थ उपलक्षणम् तर्हि फलवाक्यमस्ति यजेत स्वर्गकामः इति वाक्यम् तत्र यजिः अनुवादः इत्युक्तं किल न केवलम् अनुवादः अवयुत्य अनुवादो नाम अत्र यजिः अस्ति यागमात्रस्य अनुवादकं न अनुवादकः न यजि धातुः सर्वधात्वर्थ अनुवादकम् यजिपदम् वक्तव्य एकदेश कथनम् उपलक्षणम् सर्वधात्वर्थ उपलक्षणम् यजेत स्वर्गकामः इत्यत्र यद्यपि यजिः पठितः तथापि तेन यजिना सर्वेपि धात्वर्थाः स्वीकर्तव्याः ज्योतिष्ठोमपदं छत्रिन्यायेन सर्वनामधेयम् ज्योतिष्ठोमपदं याग दान होमानां नामधेयम् यद्यपि ज्योतिष्ठोम शब्दः यागनामधेयम् इति भाति परन्तु छत्रिन्यायेन यथा छत्री शब्दः छत्री अछत्री समुदाये प्रवर्तते तद्वत् ज्योतिष्ठोम शब्दः याग अयाग समुदाये प्रवर्तते इति चेत् तदानीं यदा किम् आगतं ददाति जुहोति यजते इति त्रीणि वाक्यानि विभिन्नां भावनां न बोधयन्ति इति पूर्वपक्षः अवस्थितः मात्रवृत्ति धर्मस्य विजातीय यागत्वादेः इति ग्रन्थः तत्र पूर्वपक्षी पृष्टवान् यजेत स्वर्गकामः इत्यत्र एकः यागः न विधीयते परन्तु स्वर्गभावना एका विधीयते तस्याः अविशेषेण यागः दानं होमः इति सर्वेपि विषयाः प्राकरणिकाः तस्मिन् प्रकरणे पठिताः यागदान होमाः विषयाः भवन्ति इति कृत्वा यागदानादिविषयकः एकः प्रयत्नः तत्र विधीयते इति पूर्वपक्षिणा उक्ते तत्र समाधत्ते तत्र यजेत स्वर्गकामः इत्यत्र विजातीय यत्नः एव विधीयते कुतः इति चेत् यागत्वं यागमात्रवृत्ति होमत्वं होममात्रवृत्ति कार्यमात्रवृत्ति धर्मः यागत्व होमत्वादिः तस्य किंचित् कारणं प्रति कार्यतावच्छेदकत्वं वक्तव्यम् यथा घटमात्र वृत्तिधर्मस्य घटत्वस्य किंचित् कार्यतावच्छेदकत्वं भवति पटमात्र वृत्तिधर्मस्य पटत्वस्य किंचित् निरूपित कार्यतावच्छेदकत्वं भवति तद्वत् कार्यमात्र वृत्तिधर्मस्य इत्यस्य अर्थः कार्यं यागादिः तन्मात्र वृत्तिधर्मस्य कार्यपदेन कार्यविशेषः उच्यते यागमात्र वृत्तिधर्मस्य यागत्वस्य किंचित् कार्यतावच्छेदकत्वम् होममात्र वृत्तिधर्मस्य किंचित् कार्यतावच्छेदकत्वम् इत्यर्थः एवञ्च
यागत्वावच्छिन्नं प्रति कारणत्वेन उपस्थितः यत्र विजातीयः इति लभ्यते। यागत्वावच्छिन्न कारणं यत्र होमत्वावच्छिन्न कारणात् यत्रात् विजातीयः इति कल्प्यते। तथा च एकस्य यत्नस्य यागदान होम विषयकत्वं नास्ति। अत्र प्रधान युक्तिः यागत्वादिकं कार्यविशेषे नियतं वर्तते इत्येव। एवञ्च धात्वर्थवैजात्येन भावनायाः यत्नस्य वैजात्यं सिद्ध्यति। तथा च शब्दान्तरात् कर्मभेदो नाम विभिन्न धात्वर्थक शब्दात् कर्मभेदः इत्यर्थः। विभिन्न धात्वर्थकत्वं शब्दान्तरत्वम् इति। प्राचीनैः शब्दान्तरात् कर्मभेदः इत्यस्य धातुभेदात् कर्मभेदः इति व्याख्यानं कृतम्। एते तावत् तथा न वक्तव्यम् इति वदन्ति। एतेषाम् आशयः विभिन्न धात्वर्थकत्वं शब्दान्तरत्वम् अतएव तिस्र आहुतिर्जुहोति इत्यत्र संख्यया होमभेदे सिद्धे शब्दान्तरादेव उक्तविधात् भावना भेदः न तु मूलोक्तादिति ध्येयम् इति ग्रन्थः। तिस्र आहुतिर्जुहोति इति वाक्यमस्ति। आमनमस्यामनस्य देव इति तिस्र आहुतिर्जुहोति इति वाक्यम्। तत्र तिस्रः इति तृत्वसंख्या धात्वर्थे उक्ता वर्तते। तिस्रः आहुतिः जुहोति इत्यत्र आहुतिषु होमेषु तृत्वं शब्दतः उक्तं वर्तते। तत्र तृत्वसंख्यया धात्वर्थनिष्ठया कर्मभेदः इति प्राचीनाः वदन्ति। एते वदन्ति तथा न वक्तव्यम्। संख्यया होमभेदः सिद्धः। होमभेद सिद्धश्चेत् भिन्न धात्वर्थकत्व रूप शब्दान्तरादेव तत्रापि कर्मभेदः। धात्वर्थो होमः तृत्वसंख्यया भिन्नो लब्धः। भिन्ना हि धात्वर्थाः होमाः इति तृत्वसंख्यया लब्धे सति शब्दान्तरात् भिन्न धात्वर्थकत्वात् भावनाभेदः इति सिद्धान्तः तत्र कृतः खण्डदेवाचार्येण। अपि च ज्योतिष्ठोमने यजेत स्वर्गकामः इत्यत्र स्वर्गभावना विहिताम् अनूद्य सोमेन यजेत दाक्षिणानि जुहोति हिरण्यम् आत्रेयाय ददाति इति वाक्यैः यागदान होमाः विधीयन्ते इति कथनमयुक्तम्। तथा सति प्राप्तां भावनाम् अनूद्य होम याग दानानाम् अनेकेषां विधाने सति वाक्यभेदापत्तिः प्राप्ते कर्मणि नानेकः
विधातुं शक्यते गुणः अप्राप्ते तु विधीयन्ते बहवोऽपि एकयत्नतः इति हि वार्तिकम्। तथा च वाक्यभेदापत्या तत्तत् गुण धात्वर्थ उभय विशिष्ट भावना विधानं वक्तव्यम्। सोमेन यजेत इत्यत्र सोमगुण त्याग उभय विशिष्ट भावना विधीयते। हिरण्यवाक्येऽपि हिरण्य आत्रेय दान अनेक गुण विशिष्ट भावना विधातव्या। एवञ्चेत् तर्हि किमायाति एवं भवता यदि अंगीक्रियते तर्हि चातुर्थिक न्यायः प्रसरति। चतुर्थाध्याये अन्ते कश्चित् विचारः ज्योतिष्ठोमपदम् अप्रसिद्धार्थकम् यथा राजसूयपदम् अप्रसिद्धं भवति। तत्र कश्चित् न्यायः वर्तते। पदम् अज्ञातसन्दिग्धं प्रसिद्धैः अपृथक् श्रुति निर्णीयते निरूढं तु न स्वार्थात् अपनीयते इति श्लोकः। अस्यायमर्थः यत् पदम् अज्ञातसन्दिग्धं भवति नाम यस्य पदस्य अर्थः अज्ञातः यस्य पदस्य अर्थः संदिग्धः तत् पदम् प्रसिद्धार्थकपदैः समभिव्याहृतं भवति चेत् तदनुसारेण स्वार्थ निर्णायकं भवति। निरूढं तु न स्वार्थात् अपनीयते। यत् पदम् अर्थे कस्मिंश्चित् निरूढं भवति तस्य स्वार्थात् अपनयः न भवति। इदानीम् उदाहरणं द्वयं वर्तते एकैकत्र। राजसूयपदमस्ति। राजा राजसूयेन स्वराज्यकामो यजेत इति वाक्यम्। तत्र राजसूयपदम् अप्रसिद्धार्थकं भवति। तर्हि किं कर्तव्यम्? यजेत इति यजिपदं वर्तते। यजिपदस्य इष्टौ पशुयागे सोमयागे च वृत्तिः वर्तते। यजिपद समभिव्याहारात् राजसूयपदम् इष्टि पशु सोम परम् इति निर्णीतम्। राजसूयो नाम इष्टि पशु सोम समुदायः। परन्तु दर्शपूर्णमासपदमस्ति अग्निहोत्रपदमस्ति। तादृशानि पदानि स्वार्थे निरूढानि। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र दर्शपूर्णमासपदस्य प्रसिद्धार्थकत्वात् तत्र यजिपदम् इष्टि पशु सोम समुदाय परमिति नोच्यते।
प्रकृते चतुर्थाध्याये ज्योतिष्टोम पदम अप्रसिद्धार्थकमिति कृत्वा प्राकरणिकाः ये इष्टि पशु सोमाः यागाः तेषां फलसम्बन्धः भवतु इति पूर्वपक्षः कृतः। तत् सिद्धान्तः एवम् उक्तः एतानि वाप्तानि ज्योतिगुंषि य एतस्य स्तोमाः इति वाक्यशेषेण ज्योतिरूप स्तोमवत्व संबंधात् सोमयागमात्रे एव नाम्नः प्रसिद्धिः इत्युक्तम्। एवञ्च दर्शपूर्णमासपदवत् यजि संकोचकत्वम् प्रकृते स्वीकर्तव्यम् इति निर्णयः कृतः। चातुर्थिक न्यायेन ज्योतिष्टोमपदाभिधेयः सोमयागे एव तस्यैव स्वर्गवाक्येन फलसम्बन्धः इति सिद्धान्तः लभ्यते। पुनः शङ्कते ज्योतिष्टोमवाक्ये एव फलसम्बन्धः यागसम्बन्धश्च विधीयतां को दोषः? सोमवाक्ये च सोमद्रव्यमात्रं विधीयताम् सोमेन यजेते इति वाक्यं गुणविधिः इति अत्र पूर्वपक्षः। अत्रोच्यते अत्र समाधानं किञ्चित् अपूर्वं वर्तते। यदि सोमेन यजेत इति वाक्यं सोमगुणमात्र विधायकं भवति, ज्योतिष्टोम वाक्यं यागं तस्य फलसम्बन्धं च विधत्ते इत्युच्यते। तर्हि किम् आयाति? राजसूयन्यायः अत्र अवतरति। कथं? ज्योतिष्टोम शब्दः ज्योतिरूप स्तोमवत्वेन निमित्तेन यागविशेषे प्रसिद्धः इति सिद्धान्तः। यदि ज्योतिष्टोम शब्दः सोमयागपरः नास्ति तर्हि इष्टि पशुयागयोः ज्योतिष्टोम शब्दः नामधेयं स्यात्। इष्टि पशु यागाः ये प्राकरणिकाः सन्ति तेषां सर्वेषां ज्योतिष्टोमः इति नामधेयं स्यात्। तर्हि इष्टीनां पशूनां च प्राकरणिकानां द्रव्याणि उत्पत्तिशिष्टान्येव सन्ति इति कृत्वा सोमस्य तत्र प्रवेशः न स्यात्। एवञ्च सोमेन यजेत इत्यत्र कर्मान्तरं विधीयते इति वक्तव्यम्। तर्हि सोमेन यजेते इत्यत्र सोमविशिष्ट यागान्तरं विधीयताम् तस्यैव यागस्य फलसम्बन्धः ज्योतिष्टोमेन वाक्येन विधीयते इति कथनमेव युक्तम् इति वदति। पंक्ति समन्वयः एकवारं दृश्यताम्।
स्वर्गवाक्ये ज्योतिष्टोमेन यजेत स्वर्गकामः इति वाक्ये राजसूय न्यायेन इष्टि पशु यागानामेव फल संबंधापत्तौ राजसूय न्यायेन इष्टि पशु यागानामेव फल संबंधापत्तिः कुतः सोमेन यजयते तत्र सोमगुणमात्रं विधीयते सोमयागः इति कश्चित् यागः इदानीं नास्ति तत्र ज्योतिष्टोम शब्दः यदि सोमयाग इति पृथक् यागः नाङ्गीक्रियते तर्हि ज्योतिरूपस्तोमवत्व रूप गुणसम्बन्धात् यागान्तरपरः शब्दः इति वक्तुं न शक्यते तर्हि राजसूयन्यायः अवतरति तत्र सोमेन यजेत इत्यत्र वाक्यशेषे एतानि वावतानि ज्योतिगुंषि इत्यस्ति ज्योतिरूपस्तोमकत्वं सोमयागे एव भवति यदि सोमयागः इति किञ्चित् यागः तत्र नास्ति तर्हि ज्योतिष्टोम शब्दः राजसूयवत् भवति इति इष्टि पशुयागानामेव प्राकरणिकानां ग्रहणं भवेदिति सोमस्य तत्र अन्वयः न भवेत् एवञ्च भिन्नधात्वर्थकत्वरूप शब्दान्तरात् कर्मभेदः इति स्थितिः